श्रीसुब्रह्मण्याष्टोत्तरहृतनामावली ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ फालनेत्राय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ सिकिवाहाय नमः ॐ द्विषड्भुजाय नमः ॐ द्विषन्नेत्राय नमः ॐ शक्तिधराय नमः ॐ पिशिदासप्रभञ्जनाय नमः ॐ तारकासुरसंहत्ते नमः ॐ रक्षोबलविमर्दनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः ॐ सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ ॐ सेनानय नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तय नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ सरोद्भूताय नमः ॐ आहूताय नमः ॐ पावकात्मजाय नमः ॐ जृम्भाय नमः ఓం ప్రజృంబాయ నమ ఓం ఉజృంబాయ నమ ఓం కమలాసన సంస్థాయ నమ ఏకవర్ణాయ నమ ఓం ద్వివర్ణాయ నమ త్రివర్ణాయ నమ ఓం సుమనోహరాయ నమ చతుర్వర్ణాయ నమ ఓం పంచవర్ణాయ నమ ప్రజాపతయ నమ అహస్పతయ నమ ॐ अग्निगर्भाय नमः ॐ समीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिज्ञे नमः ॐ हरिद्वर्णाय नमः ॐ शुभकराय नमः ॐ वटवे नमः ॐ वटुवेषभृते नमः ॐ पूषाय नमः ॐ गभस्थिने नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ ॐ अमेयात्माय नमः ॐ ॐ तेजोनिधये नमः ॐ अनामयाय नमः ॐ परमेष्ठििने नमः ॐ परब्रह्माय नमः ॐ वेदगर्भाय नमः ॐ विराट् नमः ॐ पुलिन्दकन्याभट्टाय नमः ॐ महासारस्वतावृथाय नमः ॐ आश्रिताखिलदात्रे नमः ॐ चोरग्नाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्ददाय नमः ఓం శిఖండీకృతకేతనాయ నమ ఓం ఢంభాయ నమ ఓం పరమడంభాయ నమ ఓం మహాడంభాయ నమ ఓం వృషాంకపయే నమ కారణోపాత్త నమ కారణాతీత విగ్రహాయ నమ ఓం అనీశ్వరాయ నమ ఓం అమృతయ ఓం ప్రాణయామపరాయణాయ నమ ఓం విరుద్ధహంత్రే నమ ఓం వీరగ్నాయ నమ ఓం రక్తయ నమ ఓం శ్యామకంధరాయ నమ ఓం సుబ్రహ్మణ్యాయ నమ గుహాయ నమ ఓం ప్రీతయ నమ ఓం బ్రహ్మణ్యాయ నమ బ్రాహ్మణప్రియాయ నమ ఓం వంశవృద్ధికరాయ నమ ఓం వేదవేద్యాయ నమ అక్షయఫలదాయ నమ ॐ वल्लीदेवसेना समेत श्रीसुब्रह्मण्यस्वामिने नमः